करुणातरङ्गिताक्षी धृतपाशाङ्कुश पुष्पबाणचापा अणिमादिभिरावृता मयूखैः अहमित्येव विभावये भवानी। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपासाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकलसत्कचा कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता मुखचन्द्रकलङ्काभमृगनाभिविशेषका वदनस्मरमाङ्गल्यगृहतोरणचिल्लिका वक्त्रलक्ष्मी परिवाह चलन्मीनाभलोचना नवचम्पकपुष्पाभनासा दण्डविराजिता ताराकान्तितिरस्कारिनासाभरणभासुरा कदम्बमञ्जरी क्लुप्तकर्णपूरमनोहरा ताटङ्कयुगलीभूततपनोडुपमण्डला पद्मरागशिरादर्श परिभाविकपोलभूः नवविद्रुमबिम्बश्रीण्यक्कारिरदनच्छदा शुद्धविद्याङ्कुराकार द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोद समाकर्षि दिगन्तरा निजसल्लापमाधुर्य विनिर्भर्त्सित कच्छपी मन्दस्मित प्रभापूरमज्जत्कामेश मानसा अनाकलित सादृश्य चिबुकश्रीविराजिता कामेश बद्ध माङ्गल्य सूत्र शोभित कन्धरा कनकाङ्गद केयूर कमनीय भुजान्विता रत्नग्रैवेय चिन्ता कलोल मुक्ता फलान्विता कामेश्वर प्रेम रत्नमणि प्रतिपणस्तनी नाभ्यालवाल रोमाणि लता फलकुचद्वयी लक्ष्य रोमलताधारता समुन्नेय मध्यमा स्तनभारदलन्मध्य पट्टबन्धवळित्रया अरुणारुण कौसुम्भ वस्त्र भास्वत्कटीतटी रत्नकिङ्किणिकारम्य रसनादामभूषिता कामेश ज्ञात सौभाग्यमार्दवोरुद्वयान्विता माणिक्यमकुटाकार जानुद्वय विराजिता इन्द्रगोप परिक्षिप्त स्मरतूणाभजङ्घिका गूढगुल्फा कूर्म पृष्ठ जयिष्णु प्रपदान्विता नखदीधिति सञ्छन्न नमज्जनतमो गुणा पदद्वय प्रभाजाल पराकृत सरोरुहा सिञ्जानमणिमञ्जीर मण्डित श्रीपदाम्बुजा मराली मन्दगमना महालावण्य सेवधिः सर्वारुणान्नवद्याङ्गी सर्वाभरणभूषिता शिवकामेश्वरां कस्था शिवा स्वाधीनवल्लभा सुमेरु शृङ्गमध्यस्था श्रीमन्नगरनायिका चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवी संस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिगणसङ्घाता स्तूयमानात्मवैभवा भण्डासुरवधोद्युक्।